सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। चोराय उपाहारः। एकदा रात्रौ शाबरिमतिस्तस्य आश्रमस्य पाकमन्दिरं प्रविष्टवान् कश्चन चोरः। सः यदा किमपि चोरयन् आसीत् तदा तम् आश्रमवासिनः गृहीतवन्तः। आश्रमे चौर्यं कर्तुम् उद्यस्य तस्य विषये सर्वेषां महान् क्रोधः आसीत्। अतः सः सम्यक् प्रहृतः अपि। एषः इदानीमेव आरक्षाधीनः करणीयः इति अभिप्रायं प्रकटितवन्तः केचन। किन्तु गान्धीवर्यस्य अनुज्ञां विना तत् असाध्यम् आसीत्। अतः अग्रिमे दिवसे प्रातःकाले महात्मा गान्धीवर्यः उपाहारस्वीकरणाय यदा तत्र अगच्छत् तदा आश्रमवासिभिः सः चोरः तस्य सम्मुखे उपस्थापितः। चोरः कथं बद्धः इत्यादिकं गान्धीवर्यं विस्तरेण श्रावितवन्तः ते। सर्वं श्रुत्वा गान्धीवर्यः अपृच्छत्, एतस्मै उपाहारः दत्तः भवद्भिः उत न इति। उपाहारः कोऽपि न दत्त इति अवदन् आश्रमवासिनः। चोरस्य उपाहारदानादिसत्कारः किमर्थम् इति अक्रोधम् अपृच्छत् कश्चन आश्रमवासी। गान्धीवर्यः तं सकृत् गम्भीरतया अपश्यत्। क्षणं विरम्य सः आदौ एतस्मै उपाहारः दीयताम्, तत्पश्चात् एषः मत्समीपम् आनेतव्यः इति आज्ञापयत्। तथैव कृतं तैः आश्रमवासिभिः। ततश्च पुरतः आगतं चोरं स्वपार्श्वे उपवेश्य गान्धीवर्यः सुमधुरैः वाचोभिः अवदत्, भ्रातः, चौर्यकरणं महते पापाय। निर्धनत्वे बाधितः सन् भवान् एवं कर्तुम् उद्युक्तः स्यात् इति भावयामि अहम्। निर्धनता सर्वपापमूला इति अहं जानामि। सः अनिच्छतः अपि जनस्य द्वारा पापकार्याणि कारयति, एवं ननु? गान्धीवर्यस्य मृदुना व्यवहारेण सः चोरः आश्चर्यचकितः। गान्धीवर्येण चौर्यस्य वास्तविकं कारणं यत् ऊहितं तत् तस्मिन् आश्चर्यम् अजनयत्। गान्धीवर्यस्य मुखं निर्निमेषं पश्यन् सः मौनेन अतिष्ठत्। गान्धीवर्यः एव पुनः अवदत्, मित्र, अलं चिन्तया, अहम् अस्मिन् एव आश्रमे तुभ्यं कार्यं दास्यामि। एतच्च दुष्कार्यं त्यज। अस्माभिः सह साधुजीवनं यापय। एतत् अनुमतं खलु भवतः इति। महात्मनः गान्धीवर्यस्य एतानि वचनानि श्रुत्वा द्रवीभूतान्तःकरणः सः चोरः गान्धीवर्यस्य पादौ गृहन् अश्रूणि श्रावितवान्। ततः सः आश्रमे एव निवसन् सर्वाणि कार्याणि श्रद्धया कुर्वन् उत्तमं जीवनं यापयन् साधुजनः अभवत्।